अहम् अनुरुद्धः अतएव संस्कृतकाव्यानाम् ईदृशी अध्यापनशैली भवेत् इति विषयमवलम्ब्यापि अहं किञ्चित् वदिष्यामि। प्रथमं तावत् हरविजय महाकाव्यस्य प्रथमसर्गे यन्मङ्गलाचरणं वर्तते तेनैव मङ्गलाचरणेन स्वकीयस्य व्याख्यानस्य उपक्रमम् अहं करोमि। कंठश्रियं कुवलयस्तबकाभिराम धामानुकारी विकटच्छविकालकूटां बिभ्रत्सुखानि दिशतादुपहारपीत धूमोत्थ धूम मलिनामिव धूर्जटिर्वः सुखानि दिशतात् इति अत्र मङ्गलं विहितं। किन्तु यथा शैली वर्तते हरविजयकारस्य रत्नाकरस्य निगूढ़ाः अर्थाः तेन शिष्टार्थाः अर्थाः तेन अत्र उपस्थापिताः। अलकस्य टीकायां क्वचित् क्वचित् अर्थस्य स्फुरणं भवति। उपहारेषु पूजा समयेषु भक्तजन दयया पीतो यो धूमस्तेन मलिनाम् इति यत्र उत्प्रेक्षा विहिता। भक्तजनाः पूजा अवसरे यद् धूमादिकं धूपादिकं ददति शिवश्च दयया धूमपानं करोति तेन कंठः मलिनताम् उपेत तस्य कृते उपमा तेन दत्ता कुवलयस्तवकाभिराम दामानुकारी विकटच्छवि इति शब्दच्छटा वक्रोक्तिमयी शब्दच्छटा तेनात्र आविष्कृता। कुवलय नीलकमलस्तभकाभिराम दामानुकारी माल्यानुकारी विकटच्छवि कालकूटाम एतादृशी कंठश्री तस्य भगवतः शंकरस्य वर्तते इति एकः अर्थः अत्र भवति। सुखानि शोभनानि खानि इंद्रियाणि अनुकाः शृंगारिणः तेषाम् अरिः कामः विकटच्छविर्भाषण कांतिर यह कालः तयोः दाहिकाम् इति सृष्टार्थः अन्यः अत्यन्तमेव निगूढः अर्थः तत्र दुरूहत्वमपि क्वचित् भवति इति अलकेन अत्र निष्पादितः। अतएव विद्वत् कवयः कवयः केवल कवयस्तु केवलं कपयः कुलजाया सा जाया अन्याया जाया सा तु केवलं जाता इति क्वचित् सुभाषितेषु उक्तिः दृश्यते। अयम् एतादृशः कालः वर्तते रत्नाकरस्य यत् कवयः अत्यन्तमेव महान्तः पंडिताः अपि भवन्ति। ते प्रतिभाशालिनः सुकवयस्तु भवन्ति एव किन्तु पंडितायन्ते सर्वेपि कवयः अस्य कालस्य पाण्डित्यस्य कश्चन प्रकर्षः हरविजयकारेण प्रदर्शितः। भवद्भिः अयं ग्रन्थः महाकाव्यमेतत् पाठ्यक्रमे निर्धारितम् एतस्य कृते शतशो वर्धापनानि। यतो हि अस्माकं एतादृशी काचन धारणा प्रचलिता वर्तते। मिथ्या इयं धारणा काचन अस्माकं विद्वत् समाजे संस्कृत विद्वत् समाजे संस्कृताध्यापक समाजे प्रचलिता वर्तते। यद् महाकाव्यस्य चूड़ान्तं निदर्शनं माघभारवी श्रीहर्षाणां काव्यत्रय्यां वर्तते। मया असकृत् अयं प्रश्नः उत्थाप्यते यत् केन आचार्येण उक्तं यत् इयं बृहत्त्रयी वर्तते। आ भामहात् आ भरत मुने आ आनंदवर्धनात् आज पंडितराज जगन्नाथ आ अप्पय दीक्षितात् केनापि आचार्येण एतन्नोक्तं यत् संस्कृत महाकाव्यानाम् इयं बृहत्त्रयी वर्तते अन्यानि महाकाव्यानि तथा श्रेष्ठानि न सन्ति इति केनापि नोक्तम् इति तु ये आंग्लाः विद्वांसः आसन् पाश्चात्याः ते पृच्छन्ति स्म यत् सर्वश्रेष्ठानि महाकाव्यानि कानि। केनचिदुक्तं यत् माघस्य भारवे श्रीहर्षस्य महाकाव्यानि श्रेष्ठानि इति कृत्वा बृहत्त्रयी काचन महाकाव्यानां वर्तते इति तैः प्रचारितं स्यात्। अथवा हिंदी भाषायां बृहत्त्रयी भवति पंतप्रसादा निरालानां तदनुकृत्य केनचित् अध्यापकेन कथितं स्यात्। अयं तु प्रवादः। माघस्यानन्तरं रत्नाकरः जातः। रत्नाकरः माघं क्वचित् क्वचित् अतिशेते यमकालंकार प्रयोगेण उत्प्रेक्षा प्रयोगेण माघम् असौ अतिशेते इति आचार्याः स्वयमेव आमनन्ति। राजशेखरादयः मंखस्य महाकाव्यं वर्तते श्रीकंठचरितम् अत्यन्तमेव रमणीयं महाकाव्यं वर्तते। शिवस्वामिनः महाकाव्यं वर्तते कप्युणाभ्युदयः। अयमपि एतदपि महाकाव्यम् अत्यन्तमेव रमणीयं। मया एतत् इयं महाकाव्यत्रयी अधीता
मयापि एका सूची निर्मिता। तत्र 20 महाकाव्यानि सन्ति। तानि परस्परम् अतिशेरते। किंचित् महाकाव्यं श्रेष्ठमिति वक्तुं न शक्यते। तत्र कर्णपूरस्य पारिजातहरणं वर्तते। एतावत् रमणीयं काव्यं वर्तते, हृदयाह्लादकारी काव्यं वर्तते। समग्रस्य भारतस्य तथा यथा वर्णनं तेन कवि कर्णपूरेण कृतं। श्रीकृष्ण स्वर्गाद् अवरोहणं कुर्वन् समग्रां भारतधरित्रीं पश्यति। तेन यथा दृष्टं भारतं निसर्गः सर्वस्य भारतस्य तेन तत्र निरूपितः। श्री नीलकंठ दीक्षितस्य महाकाव्यानि वर्तन्ते, त्रीणि महाकाव्यानि। कालिदासं प्रायशः कालिदासतुलामधिरोहति अयं कविः। एतादृशमेव महाकाव्यं वर्तते हरविजयं। किञ्चित् क्लिष्टं क्वचित् क्वचित् वर्तते, किन्तु पाण्डित्यस्य प्रकर्षः कश्चन श्रीहर्षेण तत्र सम्पादितः। एतादृशानां काव्यानां का खलु अध्यापनशैली भवेत् इति संक्षेपेण अहं किञ्चित् विचारं करोमि। मम तावत् मतौ एतदेव स्फुरति यद् द्विधा संस्कृतकाव्यानां संस्कृतग्रन्थानां वा अध्यापनशैली भवितुमर्हति। एका तु पारम्परिकी शैली भवेत्। पारम्परिकशैल्यां यथा अस्माकं गुरुकुलप्रणाल्यां काव्यानाम् अध्यापनं विधीयते तथा अध्यापनं भवत्येव। प्रथमम् अन्वयः भवति, दण्डान्वयो वा भवतु, खण्डान्वयो वा भवतु, अनन्तरं च टीका तस्य विधीयते, भावार्थः प्रदर्श्यते इति तत्र प्रतिपङ्क्ति अध्ययनं विधीयते। अन्या काचन आधुनिकी गवेषणपरा अनुसन्धानपरा प्रणाली संस्कृतकाव्यानां संस्कृतशास्त्रग्रन्थानां वा अध्ययनस्य वर्तते। पारंपरिक प्रणाल्यां टीका, समीक्षा, वार्तिक, चूर्णिका, भाष्यादि नाना पद्धतयः व्याख्यायाः सन्ति। तेषां स्वरूपं ज्ञायते, तदहं न विवृणोमि। किन्तु अत्र अयं विशेषः भवति यत् काव्यस्य अन्तरङ्गपरीक्षणं भवति, काव्यस्य मर्मावगाहनं भवति, पङ्क्तीनां तत्र भेदनं क्रियते, ग्रन्थग्रन्थीनां तत्र विमोचनं क्रियते इति अस्याः पारंपरिक पाठन पद्धतेः अध्यापन पद्धतेर्वा विशेषः वर्तते। आधुनिक पद्धतेरपि केचन विशेषाः सन्ति। तत्र बहिरंग परीक्षणं भवति। उपरिष्टात् सर्वम् आलोक्यते, किन्तु तेन साकल्येन यत् परिदृश्यं काव्यस्य तद् अन्विष्टं संजायते। तत्र कानिचित् सोपानानि भवन्ति बहिरंग परीक्षणस्य। आदौ ग्रंथकर्तुः काव्यकर्तुर्वा परिचयः देयः, तस्य वंश परंपरा परिचयः देयः, समकालिकी राजनैतिकी आर्थिकी सामाजिकी या दशा तस्य ग्रंथकारस्य काव्यकारस्य वा वर्तते तस्याः परिचयः देयः। तादृशीनां राजनैतिक आर्थिक सामाजिक परिस्थितीनां तस्य काव्य निर्माणे कीदृशः प्रभावः प्रतिफलितः इत्यपि तत्र विचारः करणीयः। काल निर्धारणम् इदं प्रथमतया तस्य करणीयं। कस्मिन् काले जाता इति तु अस्माभिरपि पारम्परिकशैल्यामपि इदानीं क्रियते एव। पितृपितामहादीनां परिचयः देयः, तस्य आजन्मनः आमृत्योर्जीवनयात्रा वृत्तं यदि लभ्यते तर्हि तद् उपस्थापनीयं। तदनु तदीयानां रचनानां परिचयः देयः। आलोच्यायाः कृतेः विषयवस्तु स्रोतः किम् इति उभयोः परिचयः देयः। तद्गतं वैशिष्ट्यं तत्र विचारणीयम्। अनन्तरं च तत्र रसाः, भावाः, अलङ्काराः, गुणाः, रीतयः, व्यञ्जनाः, वक्रोक्तयः, शास्त्राध्ययनं, कवेः वैदुष्यम् इत्यादि क्रमशः तत्र एतेषां विचारः क्रियेत। टीकापद्धत्यामपि प्रतिपद्यम् अलङ्काराणां गुणानां रीतीनां निदर्शनं भवति। यत्र साकल्येन समग्राध्ययन पुरस्सरम् एतादृशं निदर्शनं क्रियते इति किञ्चित् अन्तरं जायते। अनन्तरं च सम्बद्धां कृतिम् आश्रित्य प्राचीन काले याः टीकाः विरचिताः तासां परिचयो देयः। टीका वैशिष्ट्यमपि तत्र विशदीकरणीयम्। आधुनिक विदुषां या समीक्षा भवन्ति तासामपि परिचयो देयः। आचार्याणां यदि क्वचित् तत्र मन्तव्यं वर्तते एतत् काव्यकारमधिकृत्य तस्यापि तत्र विवरणं देयम्। पूर्ववर्ती कवीनां प्रभावः यदि अत्र वर्तते
तस्यापि विचारः करणीयः। परवर्तिषु कविषु अस्य यदि प्रभावः प्रतिफलितः तस्यापि विवेचनं करणीयम्। अनन्तरं च दोषाः यदि अस्य कवेः केचन सन्ति, न्यूनताः दुर्बलपक्षाः यदि अस्य वर्तन्ते, तर्हि तेषामपि परिचयो देयः इति आधुनिक अध्यापनप्रणाल्या शिक्षणप्रणाल्याः काव्यानां सन्दर्भे केचन विशेषाः भवन्ति। उभयोरपि सामञ्जस्यं भवतु, उभयोरपि उपादेयता वर्तते इति अहं मन्ये। यतोहि अन्तरङ्गपरीक्षणमपि अनिवार्यं भवति, बहिरङ्गपरीक्षणमपि अनिवार्यं भवति। तेव प्राच्यप्रतीच्ययोः आधुनिक पारम्परिकाधुनिकयोः रीत्योः समागमः अस्माकम् अध्यापनशैल्यां सम्प्रति अपेक्षते इति मम निवेदनम्। आधुनिक अध्ययन पद्धत्याम् अनुसन्धानप्रविधीनां प्रविधीनां विशिष्टः विनियोगः क्वचित् जायते। रिसर्च मेथोडोलॉजी तत्र विनियुज्यते। अनन्तरं च तटस्थभावेन क्वचित् परीक्षणं भवति, क्वचित् क्वचित् तु शवपरीक्षणमिव परीक्षणं भवति। यथा पोस्ट्मार्टम क्रियते वैद्यैः चिकित्सकैः, तथा तस्य काव्यस्य तथा परीक्षणं क्रियते। पारंपरिकशैल्यां तु संप्रदायानुवर्तनं भवति। गुरुशिष्यपरम्परायां यथा तत् काव्यं व्याख्यातं, तस्य व्याख्यानपरम्परा अनुह्रियते इति तत्र काचन परम्परायाः सातत्यं परम्परायाः किञ्चित् सातत्यं तत्र वर्तते। ग्रन्थस्य प्रतिपङ्क्तिपाठः तत्र विधीयते। तेन अन्तरङ्गम् अवगाहनं विधीयते, काव्ये मर्मावगाहनं भवति। अत्र यथा तटस्थभावेन शवपरीक्षणमिव क्रियते तथा न क्रियते, किन्तु ताटस्थ्यमपि गुणः वर्तते। तत्र क्वचित् क्वचित् अतिरेकेण प्रशंसा भवति, यदा मर्मावगाहनं विधीयते, भावुक सहृदयतया प्रशंसा भवति। अत्र ताटस्थ्येन विवेचने तत्र मूल्याङ्कने विषयनिष्ठता ऑब्जेक्टिविटी आयाति, तत्र विषयनिष्ठता सब्जेक्टिविटी भवेत् इत्यपि अन्तरं जायते। आधुनिक अध्ययन पद्धत्यां समग्रं मूल्याङ्कनं संभाव्यते। पारंपरिक अध्यापन पद्धत्यां खण्डशः प्रतिपङ्क्ति परिशीलनं जायते इति उभयोस्तारतमिक विशेषाः केचन सन्ति। एतान् विशेषान् आदाय अहं मन्ये यदस्यां कार्यशालायां रत्नाकरस्य हरविजय महाकाव्यस्य सर्गद्वयी प्रति पद्यम् अध्याप्येत, अथवा प्रत्येकं पद्यस्य अध्यापनं कथं करणीयम् इति पारंपरिकदृष्ट्या विचार्येत। आधुनिकदृष्ट्या कथं कथं विचारः रत्नाकरम् अधिकृत्य विधातुं शक्यते इति केचन विषयान् अहं तदधिकृत्य उपस्थापयामि। तत्र आचार्यवर्यैः रामकुमार शर्मभिः केचन आधुनिकरीत्यापि विषयाः रत्नाकर विषये उपस्थापिताः सन्ति, तान् यथाशक्ति परिहरामि। अमृतभानो यदा वंशपरंपरा पितामह परंपरा अस्य विचार्यते हरविजयकारस्य, तदा अयं रत्नाकरः अमृतभानो पुत्रः वर्तते। अमृतभानु अस्य पितुर्नाम वर्तते। कश्चन महापंडितः अयम् अमृतभानुरासीत्। राजानको दुर्घटो नाम कश्चित् विपश्चिदपश्चिमः तस्य पूर्वजः आसीत् इत्यपि उल्लेखः प्राप्यते। स च दुर्घटो गंगारहद नाम्नि तीर्थे अध्युवास। तीर्थस्थले एतेषां पितृपरम्परया निवासः आसीत् इति ज्ञायते। यथा रामकुमार शर्मभिः उक्तं, कश्मीर नरेशस्य चिप्पट जया पीडस्य आश्रये अयं रत्नाकरः अध्युवास। अष्टम ख्रीस्त शतके तत्र नवसप्तत्युत्तर सप्तशतं वर्षादारभ्य त्रयोदशोत्तरोत्तर अष्टशतं वर्षं यावत् अस्य शासनकालः वर्तते। अयं बालबृहस्पतिरासीत् चिप्पट जयापीडः। राजतरङ्गिण्यां महान् इतिहासः कल्लणेन जयापीडमधिकृत्य लिखितः। महान् पुरुषः आसीत्, महावीरः, महाशूरः, महापण्डितोऽपि अयम् आसीत्। हरिविजय महाकाव्यस्य पुष्पिकायाम् अपि प्रशंसा अस्य कृता। अवन्तिवर्मणः शासनकालेऽपि अयं महाकाव्यकारः रत्नाकरः आसीत् इति नृपतिद्वयस्य आश्रये अयम् उवास। दीर्घजीवी अयम् अभवत्। अवन्तिवर्मणः शासनकालः 850 अष्टशतं वर्षादारभ्य चतुरशीत्युत्तर अष्टशतं वर्षं यावत् ख्रीस्ताब्दं यावत् वर्तते।
कल्हणस्तु लिखत्येव यद् एते चत्वारः कवयः मुक्ताकणः शिवस्वामी कविरानन्दवर्धन प्रथां रत्नाकरश्चागात् साम्राज्ये वन्ति वर्मणः। एते चत्वारः कवयः आनन्दवर्धनः कवित्वेन प्रथते तत्र आचार्यत्वेन तथा ख्यातिः तदानीन्तने काले तस्य नाभूत् अवन्तिवर्मणः काले कवित्वेन असौ आश्रयं तत्र लेभे। शिवस्वामी यथा मयोक्तं कफिणाभ्युदय महाकाव्यस्य प्रणेता महाकवि वर्तते। अस्यापि श्लोकाः मम्मटेन काव्यप्रकाशे उद्धृताः, हरविजयस्यापि उद्धृताः मम्मटेन श्लोकाः। अतएव आचार्यस्य वाग्देवताकारस्य मम्मटस्य महान् आदरः वर्तते शिवस्वामिनं प्रति, रत्नाकरं प्रति, मंखं प्रति। एते महाकवयः सन्ति। रत्नाकरश्चापि प्रथाम् आगात् अस्य अवन्ति वर्मणः साम्राज्ये। एतेन ज्ञायते यत् चिप्पट् जयापीडस्य शासनकाले असौ तत्र राज्याश्रये भवति स्म, किन्तु ख्यातिं सविशेषाम् असौ अवन्तिवर्मणः शासनकाले लेभे इति कल्हणस्य उल्लेखेन ज्ञायते। यथा यदा आधुनिकरीत्या वयम् अस्य कालस्य वैशिष्ट्यं विचारयामः तदा महतः सांस्कृतिकप्रकर्षस्य अयं कालः वर्तते। शारदादेशः वर्तते, कश्मीरदेशः। अस्मिन्नेव देशे ललितादित्यः कान्यकुब्जनरेशं यशोवर्माणम् अष्टमशतके पराजित्य महापण्डितम् अत्रिगुप्तं कान्यकुब्जात् कश्मीरदेशम् आनिनाय महता सम्मानेन तं तत्र प्रतिष्ठापयामास। अस्यैव अत्रिगुप्तस्य वंशे अभिनवगुप्तः महान् दार्शनिकः महाकविः प्रादुर्भूतः। तेन कश्मीरे शैवदर्शन प्रतिष्ठा संजाता। तो अत्रैव जयापीडः संजातः। पाण्डित्यस्य काव्यपरम्परायाश्च अभूतपूर्वम् उत्थानं जयापीडस्य शासनकाले कश्मीरदेशे अभवत्। यतोहि कुट्टनीमत महाकाव्यप्रणेता दामोदरः महान् कविः वर्तते। अत्यन्तं रमणीयं समुज्ज्वलं काव्यं वर्तते कुट्टनीमतं। तथैव उद्भटः, तथैव वामनः। एते एतादृशाः महान्तः आचार्याः महाकवयश्च जयापीडस्य शासनकाले तस्य आश्रये निवसन्ति स्म। विद्वान् दीनारलक्षेण प्रत्यहं कृतवेतन भट्टो भूत् उद्भटस्तस्य भूमिभर्तु सभापतिः इति कल्हणेन जयापीड विषये लिखितं यत् तस्य भूमिभर्तु सभापतिः भट्टोद्भट आसीत्। दिनारलक्षं प्रतिदिनं वेतनं लभते। स्वर्णमुद्रा भवति दिनारः, तो लक्ष्य स्वर्ण मुद्रा प्रतिदिनं वेतनम् असौ लभते इति एतादृश आदरः चिप्पट् जयापीडस्य विदुषां विषये वरीवर्ति। तथैव वामनः महान् आचार्यः, काव्यालङ्कार सूत्रवृत्तिकारः। असौ अपि जयापीडस्य शासनकाले तस्यैव राज्यसभायाम् अलङ्करोति। जयापीडः स्वयमेव नाट्यशास्त्रस्य व्याकरणस्य महान् आचार्यः। तस्य प्रशस्तेः कथं क्रियन्ते स्म इति विस्तरशः वर्णितं कल्हणेन। प्रयागे असौ गतः विजययात्रायां। नानादेशाः तेन विजितः। महावीरः आसीत्। प्रयागे कार्तिकेय मन्दिरे कस्याश्चन नर्तक्याः नृत्यं दर्शम् असौ नाट्यशास्त्रस्य कानि कानि कर्णानि अया अत्र प्रदर्शितानि इति विवेचनं कर्तुम् आरेभे। सा नर्तकी तु अत्यन्तमेव अभिभूता इति कल्हणेन तत्र वर्णनं कृतं। क्षीरस्वामिनम् असौ काश्मीरदेशम् आनिनाय। क्षीरस्वामी तु अमरकोश टीकाकारः महान् वैयाकरणः वर्तते। तस्मात् क्षीरस्वामिनः अष्टाध्यायी महाभाष्यं च येन अधीतं जयापीडेन। एतादृश महापण्डितः असौ आसीत्। तो अस्य आश्रये अयं हरविजयकारः रत्नाकरः अपि आसीत्। अन्यच्च क्वचित् क्वचित् अन्येषां कवीनाम् उल्लेखः अनेन कृतः। तेन तेभ्यः कविभ्यः परवर्तित्वम् अस्य ज्ञायते। सप्तत्रिंशत्तमे सर्गे हरविजये अंकोत्थ नाटक इवोत्तम नायकस्य नाशं कविर्व्यधत् यस्य मुरारिरित्थम् इति श्लेषेण मुरारिः कृष्णः, मुरारिः अनर्घराघव नाटककारः मुरारिः। यतोहि यत्र नाटक अंक इति शब्दः अपि प्रयुक्तः, तो सर्वेषु शब्देषु श्लेषः वर्तते। तो मुरारेः महाकवेः अनर्घराघवकारस्य नाट्यकारस्य उल्लेखः अनेन कृतः। अतएव भवभूतेरनन्तरं मुरारेरनन्तरम् अयं रत्नाकरः हरविजयकारः प्रादुर्भूतः इति अस्माभिः सुकरम् अनुमातुं शक्यते अथवा ज्ञातुं शक्यते। क्षेमेन्द्रेण प्रशस्तिः अस्य कृता। अभिनवगुप्तस्य शिष्यः वर्तते क्षेमेन्द्रः। सुवृत्ततिलके तेन प्रतिकवि वैशिष्ट्यं प्रतिपादितं। तेन रत्नाकरस्य प्रशंसा क्षेमेन्द्रेण कृता। राजशेखरेण रत्नाकरस्य प्रशंसा कृता।
अ, एवं विधैः आचार्यैः अस्य रत्नाकरस्य उल्लेखः कृतः। तेन कविपरम्परायाम् आचार्यपरम्परायाम् अस्य समादरः ज्ञायते। अस्य कालनिर्धारणेऽपि सौकर्यं भवति, यतो हि क्षेमेन्द्रात् राजशेखरात् च पूर्ववर्तित्वं मुरारेश्च परवर्तित्वम् एतेन स्थाप्यते। अस्य केचन उपाधयः सन्ति। तेऽपि हरविजय महाकाव्यादेव ज्ञायन्ते। तालरत्नाकरः इति उपाधिम् असौ पंडितैः प्रदत्तः अथवा लेभे। यथा माघः घंटामाघ इति उपाधिं लेभे। वहति गिरिरयं विलम्बि घंटाद्वय परिवारित वार्णेन्द्र लीलाम् इति रेवतक पर्वत वर्णने महाकविना माघेन अत्यन्तमेव मनोहारिणी चमत्कारमयी कल्पना काचन कृता। तेन घंटामाघ इति पंडितेषु अयं ज्ञायते स्म। तथैव हरविजयस्य ऊनविंशतितमे सर्गे तादृशमेव वर्णनम् अनेन कृतम्। अस्ताचलावलम्बि रविबिम्बतयोदयाद्रि चूडोन्मिषत् सकलचन्द्रमया च सायम् संध्या प्रणत्त हरहस्त ग्रहीत कांस्य तालद्वयेन समलक्ष्यत नाकलक्ष्मी। यथा पर्वतस्य एकस्मिन् पक्षे अस्ताचलावलम्बी रविबिम्बः लम्बते, अपरस्मिन् पक्षे च उदय उदयकाले चंद्रमा दृश्यते। तथैव संध्यायां यदा हरः नृत्यं करोति तर्हि तालं हस्तयोः गृह्णाति। कांस्यवाद्यं भवति तालं, नाट्यशास्त्रे वर्णितं तेन। तालद्वयं यदा असौ हस्तयोः गृह्णाति तादृशी नाकलक्ष्मी भवति। हरस्य ताण्डवकाले यादृशी शोभा पर्वतस्य उभयोः पक्षयोः अस्तं गच्छतः भास्करस्य उदयं प्राप्नुवतश्च चन्द्रमसः शोभया भवति इति अनेन अनया उत्प्रेक्षया तालरत्नाकर इति उपाधिः पंडित परंपरायाम् असौ प्राप इति ज्ञायते। विद्यापतिः वागीश्वरः इति उपाधिद्वयमपि असौ प्राप्नोत् इति ज्ञायते। तस्यैव महाकाव्यस्य पुष्पिकाभिः अन्यैश्च उल्लेखैः। वक्रोक्ति पंचाशिका तस्य रमणीयं काव्यं वर्तते। काव्यमाला गुच्छकेषु क्वचित् प्रकाशितं वर्तते। ध्वनिगाथा पंजिका महत्वपूर्णं वर्तते। अयं ग्रन्थः महत्वपूर्णः ग्रन्थः वर्तते। आनन्दवर्धनेन ध्वन्यालोके प्राकृतभाषायां या सर्व गाथा उद्धृताः सन्ति तासां सर्वासां गाथानां संस्कृतछायां विधाय टीका अनेन तत्र ध्वनिगाथा पंजिकायां विहिता। महान् उपक्रमः कृतः, यतो हि संस्कृतं तु अभ्यस्यते ज्ञायते पंडित परंपरायां। बहवः पंडिताः प्राकृतं नैव अवगच्छन्ति। आनन्दवर्धनेन तु भव्यः प्राकृत गाथा उद्धृता। अतएव तेषाम् उपकाराय प्राकृतं जनसमाजात् दूरीभूतं वर्तते। दशम शतके नवम शतके संस्कृतं तु विराजते तत्र परंपरायाम्। अपभ्रंशः आयाति, अन्या नवीना भारतीय भाषा उदयन्ते। ते प्राकृतं तथा लोकभाषा नास्ति अस्मिन् काले। संस्कृतं तु तथापि वर्तते प्रचलितम्। अतएव ध्वनिगाथा पंजिकायां प्राकृत भाषाणामेव छायां प्रदाय कथं ताः अवगन्तव्याः इति दिक् अनेन प्रदर्शिता। अनन्तरं च हरविजय महाकाव्यम् इति ग्रन्थत्रयम् अस्य ज्ञायते। ध्वनिगाथा पंजिका भंडारकर अनुसंधान संस्थाने अस्य पाण्डुग्रन्थः वर्तते। अनन्तरं च ब्रजेश कुमार शुक्ल महोदयेन सम्पादनम् अस्य कृतं, प्रकाशितं च पुस्तकमिदं। रत्नाकरः हरविजय महाकाव्यं पूरयितुं न शशाक। गणपतिना केनचिदस्य पूर्तिर्विहिता इति कृष्णमाचार्यः उल्लिखति स्वकीये क्लासिकल हिस्ट्री ऑफ संस्कृत लिटरेचर इति ग्रंथे। किंतु अन्यत्र मया तादृशः उल्लेखः न प्राप्तः। तथापि एतत् किंचित् प्रमाणम् अत्र स्यात् इति अहं मन्ये। यतो हि अलकस्य टीका 44 सर्गस्य मध्यभागं यावदेव वर्तते। तो एतावता एव अलकेन, अलकस्तु रत्नाकरस्य शिष्यः वर्तते, तो तेन रत्नाकरस्य हरविजय महाकाव्यम् एतावत् पर्यन्तमेव दृष्टम् इति कृत्वा एतावत् पर्यन्तमेव तेन आटीकितम्। अनन्तरं च केनचित् प्रवर्तिना पंडितेन अस्य महाकाव्यस्य पूर्तिः कृता इति ज्ञातुं शक्यते। इष्टीन् कृते सूचीपत्रे वल्लभदेवस्य टीका हरविजय महाकाव्यस्य उल्लिखिता।
एतदपि कृष्णमाचार्यः सूचयति। अलकस्य टीका यथा मया कथितं प्रकाशिता वर्तते 44 तमस्य सर्गस्य मध्यभागं यावदेव इयं प्राप्यते। रत्नाकरस्य अयं शिष्यः वर्तते। अ, अ, विषमपदभञ्जनम् अत्र अनेन कृतं वर्तते, यथा रामकुमार शर्मभिः सूचितम्। अयं राजानक जयानक सूनुः वर्तते। मम्मट भट्टस्य समकालिकः अयं वर्तते। काव्यप्रकाशस्यापि अपूर्णस्य दशमोल्लासस्य पूर्तिः अनेन विहिता। यतोहि एतदपि पंडित परंपरायां प्रसिद्धं वर्तते यत् दशम उल्लासः परिकरालंकार निरूपणं यावदेव मम्मटेन लिखितम्। अनन्तरं च अनेन अलकेन पूर्तिः कृता। अतएव अपूर्णग्रन्थानां पूर्तौ अभ्यासः अस्य कश्चन आसीत् इति ज्ञायते अलकस्य। लघुपंजिका नाम्नी शंकरकंठस्य टीका काचन आसीदिति स्टीन् महोदय स्वकीय सूचीपत्रे लिखति। इयं टीका तु न प्राप्यते, किन्तु 17 तमे शतके रत्नकंठेन काचन टीका लिखिता इत्यपि उल्लेखः प्राप्यते। अतएव महाकाव्यस्यास्य प्रचारः आसीत्। केचन आधुनिकाः विद्वांसः एनं प्रवादम् उत्थापयन्ति यत् एतादृशानि महाकाव्यानि न कुत्रापि अधीयन्ते स्म, एतानि विलुप्तानि, एते गर्तं गतानि इति तु शोभनमेव, यतोहि एतानि महाकाव्यानि न सन्ति तथा अध्येतव्यानि इति केचन अत्यन्तम् आधुनिकाः विद्वांसः समामनन्ति। किन्तु एतेषां प्रचारः वर्तते, एते आटीकिताः भवन्ति इति टीका परम्परया ज्ञायते। एतेषां समादरः आसीत् इति इदानीं ज्ञायते। केचन आधुनिकाः विद्वांसः शोधं कृतवन्तः हर विजयम् अधिकृत्य। तत्र महान् पंडितः वर्तते डेविड स्मिथ, विद्वान् वर्तते। तेन रत्नाकराज हर विजय एन इंट्रोडक्शन टू द संस्कृत कोर्ट एपिक इति ग्रन्थः प्रणीतः वर्तते ऑक्सफोर्ड यूनिवर्सिटी प्रेसतः। अयं प्रकाशितः वर्तते। अतएव रत्नाकरं प्रति उन्मुखा भवन्ति नवीना अपि विद्वांसः इति ज्ञायते। अयं विशालतमं महाकाव्यं वर्तते। 50 सर्गाः अत्र सन्ति। एकविंशत्युत्तर त्रिचत्वारिंशत् शतं पद्यानि अत्र सन्ति। 4321 पद्यानि तत्र सन्ति इति संक्षिप्य आधुनिकदृष्ट्या अध्यापनशैल्याम् एतादृशः परिचयः दातुं शक्यते इति मया निवेद्यते। अनन्तरं च विषयवस्तु विस्तरशः अत्र विशदीकर्तुं शक्यते। समयः अथवा समाप्नोमि। 5 निमेषेषु समाप्तिं करिष्यामि, अथवा भवन्तः निर्दिशन्तु। स्वीकुर्वन्तु समयं। यथाशक्ति वर्णनं करोमि, यतोहि महान् अयं विषयः वर्तते। एकमेव कविं रत्नाकरसदृशम् आदाय बहवः होराः अवसिताः स्युः विवेचने। अस्मिन् एतादृशं विषयवस्तु वर्तते यत् प्रथमात् एकादश सर्गात् अंधकासुरविनाशाय शिवस्य स्वकीयैः अमात्यैः परामर्शः वर्णितः। महान्ति वर्णनानि अत्र सन्ति, अत्यन्तमेव दीर्घानि वर्णनानि सन्ति। एतादृशैः वर्णनैः आधुनिकाः उद्विजन्ते क्वचित् क्वचित्, किन्तु इयम् अस्माकं शैली वर्तते। अत्यन्तमेव विशदं निरूपणं क्रियते, सूक्ष्मेक्षिकया सर्वं दृश्यं निरूप्यते इति काचन शैली वर्तते। निसर्गः तत्र भवति, प्रकृतिस्तत्र भवति। अतएव धैर्यं तत्र अवलम्बनीयम् एतादृशानां महाकाव्यानाम् अनुशीलने। तो तत्रापि प्रथमेषु एकादशेषु सर्गे बहवः अन्याः विषयाः सन्ति। नगरीवर्णनं वर्तते प्रथम सर्गे, शिववर्णनं वर्तते, अनन्तरं च ताण्डववर्णनम्, अत्यन्तमेव मनोहारि ताण्डववर्णनं वर्तते। षड्ऋतुवर्णनं वर्तते। षड्ऋतवः शिवम् उपयान्ति, स्तवनं कुर्वन्ति। तस्मिन् स्तवे शैव दर्शनस्य अगाधं ज्ञानं तेन प्रदर्शितं। षष्ठे सर्गेपि शैव दर्शनस्य तेन चूडान्तं ज्ञानं प्रदर्शितं। महान् पंडितः अयम् आसीत्। शैव शास्त्रं तेन सम्यक् अधीतम् इति ज्ञातुं शक्यते। नाट्यशास्त्रं तु तेन सम्यक् अभ्यस्तं। यतोहि नाट्यशास्त्रं यदि नैव अधीतं तर्हि हरविजय महाकाव्यस्य प्रथम द्वितीय सर्गयोः तत्र तथा अवबोधः न जायेत। यतोहि तेन बहवः नाट्यशास्त्रस्य पारिभाषिकाः शब्दाः प्रयुक्ताः शिवस्य ताण्डववर्णने। द्वादश सर्गात् चतुर्विंश सर्गाच्च शिवगणानां विहारः, जलक्रीडा, चंद्रोदय, शृंगार, विरह, पानुगोष्ठी प्रभृतयो विषयाः तेन वर्णिताः। अनन्तरं च शिवदूतः, कालमुसलः,
स्वकीयस्य स्वामिनः सन्देशम् अन्धकाय ददाति। स सन्देशः नानासर्गेषु तेन विस्तारितः। 20 सर्गेषु युद्धवर्णनं कृतम्। 31तमात् 50तमं सर्गं यावत् एतादृशं विपुलं युद्धवर्णनम् अत्र अ, अ, विहितं वर्तते। चण्डीस्तुतिः मध्ये आयाति, रमणीया स्तुतिः, तत्र शाक्तदर्शनं वर्तते। सप्तोत्तर षोडश शतं पद्येषु 167 पद्येषु 47तमे सर्गे चण्डीस्तुतिर्वर्तते। अतएव शैव दर्शनस्य शाक्त संप्रदायस्य गहनं ज्ञानं नाट्यशास्त्रस्य चूडान्तं पाण्डित्यम् अयं निदर्शनीकरोति। अस्य काव्यस्य सम्यक् पाठेन शैवशास्त्रे शाक्तदर्शने नाट्यशास्त्रे च पाण्डित्यं जायेत इत्यपि अस्य काव्यस्य अध्ययनस्य माहात्म्यं वर्तते। श्रोता यदि विचार्यते तर्हि एतद् अस्माभिः ज्ञायते यत् मत्स्यपुराणस्य नवोत्तर सप्तशततमे अध्याये 179th अध्याये अंधकासुर वृत्तान्तं वर्णितम्। अन्येषु पुराणेषु शिवपुराणेपि अंधकासुर वृत्तान्तं वर्तते। तो तदेव वृत्तान्तं तदेव कथा वस्तु रत्नाकरेण अत्र गृहीतं वर्तते। अयमपि शोधस्य विषयः भवितुमर्हति यत् मत्स्यपुराणे शिवपुराणे अन्येषु पुराणेषु अंधकासुर वृत्तं यथा प्रतिपादितं प्रत्यपादिपुराणकारैः तत्र तस्य च हरविजयकार प्रतिपादनस्य च कः विशेषः, किंचित अनेन पुराणेभ्यः गृहीतं किं किं गृहीतं किं किं च नवीनं तत्र आपादितम् इति अध्ययनस्य विषयः भवितुमर्हति इति अनुसन्धातॄणां कृते अयं विषयः भवितुमर्हति। अत्र कीदृशं काव्यम्, अस्य विधा निर्णयं करणीयं। महाकाव्यानि नाना प्रकाराणि भवन्ति। तत्र भोजेन शास्त्रकाव्यं काव्यशास्त्रं काव्यं चेति त्रिविधं काव्यं प्रत्यपादि। तो शास्त्रे यदि काव्यं संक्रान्तं भवति तर्हि शास्त्रकाव्यं भवति। कानिचित् शास्त्राणि तथा भवन्ति यत् तेषु कवित्वं स्फुरति। तत्र आनन्दवर्धनः यदा ध्वन्यालोके कारिकास्वपि कवित्वं प्रदर्शयति। अभिनवगुप्तः स्वकीयेषु दर्शनग्रन्थेषु तन्त्रालोकादिष्वपि अत्यन्तमेव रमणीयां कवितां तत्र विदधाति निदधाति। एतत् शास्त्रकाव्यं वर्तते। काव्यशास्त्रम् अत्र पोएटिक्स् इत्यर्थे नैव भोजेन प्रयुक्तं। काव्ये यदि शास्त्रं संक्रान्तं भवति तर्हि काव्यशास्त्रं तत्र भवति। एतादृशः अयं ग्रन्थः वर्तते रत्नाकरस्य हरविजय महाकाव्यं, यत् काव्ये शास्त्रं प्रतिपदम् अत्र पिनद्धं वर्तते, निबद्धं वर्तते इति शास्त्रकाव्यम् इदानीं कथ्यते। नवीनैः संस्कृतसाहित्येतिहासेषु शास्त्रकाव्य इति काचन विधा कीर्तिता। तो रत्नाकरस्य हरविजय शास्त्रकाव्यमित्यपि कथ्यते, यतोहि शास्त्रस्य तत्र निदर्शनं काव्ये अनेन विहितम्। गर्वोक्तया तेन भव्यः कृता। हरविजयस्य अन्ते प्रायशः 6 श्लोकाः तस्य सन्ति। अत्यन्तमेव स्वकीयस्य काव्यस्य अभिमानः तस्य चेतसि वर्तते। कृतप्रणयो मम प्रबन्धे अपि शिशुरकविः कविप्रभावात् भवति। यदि मम प्रबन्धे प्रणयः क्रियते तर्हि शिशुरपि अकविरपि कविः तेन भवेत्। भवति कविश्च महाकविः क्रमेण इति कथयति। यः कविर्वर्तते सो मम महाकाव्यस्य अनुशीलनेन महाकवित्वं प्राप्नुयात् इति तेन स्वकीयस्यैव आत्मश्लाघायां लिखितम्। ललितमधुरासालङ्काराः प्रसादमनोरमाः विकटयमकश्लेषोद्गार प्रबन्धनिरर्गलाः असदृशगताश्चित्रे मार्गे ममोद्गिरतो गिरो न खलु नृपतेश्चेतो वाचस्पतेरभिशङ्क्यते इति महती गर्वोक्तिः अनेन विहिता। एतादृश्यः मम उक्तयः सन्ति ललितमधुराः सालङ्काराः प्रसादमनोरमाः। अत्र तु प्रसादगुणः आपादितः। अनन्तरं च गोडीरीत्यां द्वितीया पङ्क्तिः लिखिता विकटयमकश्लेषोद्गार प्रबन्धनिरर्गलाः इति बहुविधा शैली तेन निदर्शनं नीता। चित्रकाव्यमपि अनेन प्रणीतम्। असदृशगताश्चित्रे मार्गे ममोद्गिरतो गरो इति असौ निदर्शयति। एवं विधं तस्य विधिर्वर्तते काव्यरचनायाः। पंचसु निमेषेषु नाट्यशास्त्र मया प्रायशः समग्रोपि यद् द्वितीयः सर्गः वर्तते तस्य श्लोकाः अधीताः।
अल्केन व्याख्या तत्र विहिता, किन्तु अल्कस्य व्याख्या समग्रः परितोषः न भवति। यतोहि अत्र न केवलं चतुर्थः अध्यायः यत् ताण्डवलक्षणाध्यायः वर्तते, तस्य समग्रं निदर्शनं शिवताण्डववर्णने अनेन प्रदर्शितं, किन्तु ये संगीताध्यायाः सन्ति, तालाध्यायः यः वर्तते, भरतस्य नाट्यशास्त्रे अष्टाविंशशतकात् चतुस्त्रिंशत् सर्गं यावत् अध्यायं यावत् सप्तसु अध्यायेषु संगीतशास्त्रस्य विषयाः विचारिताः। तेषामपि अध्ययनम् अत्र प्रतिफलितं समग्रस्य संगीतशास्त्रस्य। अत एव ते अध्यायाः विशिष्य अध्येतव्याः भवन्ति। अस्य ताण्डववर्णनं यद् वर्तते, चतुर्थाध्यायः तालाध्यायादयश्च नाट्यशास्त्रस्य। किञ्चित् निदर्शनं विधाय अत्र समाप्नोमि। एकमेव श्लोकम् इदानीं गृह्णामि। परस्तात् किञ्चित् अन्यया रीत्या क्वचित् विवेचनं करिष्यामि हरविजयमधिकृत्य। यस्यां रतेषु प्रथुपीन नितम्ब बिम्ब शोभा स्फुरद्दशन पंक्ति कृशांग यष्टिः कूर्मीव पुष्पधनुषः प्रियपाणिनाग्र कोणाव मर्ष मधुर पणितांग नासीत्। अत्यन्तमेव रमणीया कल्पना। अत्र क्लेशः न भवति। रुहत्वं यदा तेन पाण्डित्य प्रदर्शनं क्वचित् क्वचित् विधीयते, तदा जानता आपाद्यते, तेन पंडितानां रंजनाय क्वचित् क्वचित् तादृशं प्रदर्शनं क्रियते। अन्यथा प्रसादगुण संपन्ना शैली तेन आश्रीयते। अत्र किं वर्तते यद् पुष्पधनुषा कूर्मीव काचन अंगना कस्याश्चन अंगनायाः तनुः पुणति स्म इति वर्णनं कृतं। तो भरतेन द्विधा वीणा वर्णिता नाट्यशास्त्रे, दार्वी वीणा, शारीरी वीणा। एतद् ज्ञानम् अस्य वर्तते, अल्केन तथा न अत्र लिखितं, किन्तु मानव कायः अपि वीणायते, वीणा सदृशा भवति यदा गायति, यदा कूजनं करोति। अत्र कामशास्त्रस्यापि प्रभावः परिलक्ष्यते। तो सुरतकाले अङ्गना क्वचित् कूजितं करोति इति, कूजितानि तेन बहुविधानि वात्स्यायनेन वर्णितानि। एतदपि अत्र तस्याः कूजितम् अत्यन्तं रमणीयं वर्तते। रत्काले प्रथुपीन नितम्ब बिम्ब इति तत्र वीणायाः आकारः तेन प्रदर्शितः। दशन पंक्तिः क्वचित् तस्याः स्फुरति इति तन्त्रीणां या छटा वर्तते सा प्रदर्शिता। कामदेवः यदा वीणां वादयति तत्र अंगुलिशिकोणं गृह्णाति। तो कश्चन प्रियः स्वकीयायाः प्रेयस्याः काये नखाग्रेण क्वचित् अंकनं करोति, नखक्षतं कोमलं विदधाति, तथा तत्र क्वणति सा प्रिया तस्य, हर्षोद्गद्गदा किञ्चित् पूजनं करोति इति तस्याः कृते उपमा अनेन प्रदत्ता वर्तते। पुष्पधनुषा कूर्मी इव क्वणिता सा कृशाङ्गयष्टिरभवत् इति अत्र कथितम्। अत्र वीणायाः पक्षे एकः अर्थः, प्रेयसी प्रिययोः पक्षे एकः अर्थः, कल्पना या कृता नाट्यशास्त्रस्यापि तत्र प्रभावः, कामशास्त्रस्यापि प्रभावः। एते एवं विधा बहवः श्लोकाः सन्ति। अयं तु सरलः श्लोकः, किन्तु अन्येषु श्लोकेषु नाट्यशास्त्रम् अन्वेष्टव्यं भवति। अत एव तथा अध्ययनम् अस्य शास्त्रं शास्त्रानुबन्धी वर्तते, एकं शास्त्रं शास्त्रानुबन्धी वर्तते इति धिया अस्य नानाशास्त्राणां परिशीलन पुरस्सरम् अध्ययनं करणीयम् इत्येव उक्त्वा अत्र अहं विरमामि। मया कालातिपातः कृतः, यतोहि कालः न ज्ञातः। होरार्धेन समाप्तिं गमिष्यामि इति चिन्तितमासीत्, किन्तु घटिका नैव विलोकिता। मन्ये